ओम श्रीगुरुभ्यो नमः। हरि ओम। कक्षायाम् अभितत्त्वस्य परिष्कारः अस्माभिः दृष्टः यद्वृत्तिकारकत्वमित्येवं। तत्र चैत्रः पचति ओदनः पच्यते इत्यादौ समन्वयोऽपि दृष्टः। पाचकेन गम्यते एतदर्थमेव अयं विचारः आरब्धः। यत्र कृत् प्रत्ययेन अभिधानमस्ति, आख्यातेन च अनभिधानमस्ति। तत्र अभिधानमस्ति इति कृत्वा प्रथमा स्याद्वा, अनभिधानमस्ति इति कृत्वा तृतीया स्याद्वा इत्येवं विचारः संशयः प्रवृत्तः। अतः परिष्कारः कृतः। परिष्कारानुरोधेन तत्र तृतीया एव भवति इत्यपि निर्णयः सम्पादितः। तदुत्तरकाले औदुम्बरो यूपो भवति इत्यादावपि प्रथमा समर्थयितुं शक्यते। यद्यपि यूपस्य कर्मत्वेनान्वयः तात्पर्यविषयीभूते बोधे, तथापि तत्र प्राथमिकबोधमादाय कर्तृत्वम् उपपादयितुं शक्यते। नाम प्रथम उपपादनं कर्तुं शक्यते इत्येवम् अंशः निरूपितः। तत्र व्याख्यानं ननु भवन्मतेऽपि कर्त्राद्यभिधानात् प्रथमोपपत्तिः इत्ययुक्तम्। पाचकेन गम्यते, चैत्रेण भुक्त्वा गम्यते इत्यादौ तृतीयाद्यनापत्तेः। अकेन कृत्प्रत्ययेन कर्तुः त्वाप्रत्ययेन समानकर्तृत्वस्य च उपादानात् प्रथमायाः एव आपत्तेः इत्यतः स्वाशयं विवृणोति समानकर्तृत्वस्य। भवन्मतेऽपि मीमांसकमतेऽपि कर्त्राद्यभिधानं प्रथमाप्रयोजकमित्येवं यदुक्तं तन्नोपपद्यते। कर्त्राद्यभिधानात् प्रथमोपपत्तिः, प्रथमायाः प्रयोजकं कर्त्रभिधानं कर्त्राद्यभिधानम् इत्यादि यदुक्तं तद् न युज्यते। किमर्थं? पाचकेन गम्यते इत्यस्मिन् स्थले अनुपपत्तिरस्ति। किमर्थम्? अकेन कृत्प्रत्ययेन, अत्र नुल् स्थाने अकः, तादृश अकप्रत्ययेन अकात्मकः यः कृत्प्रत्ययः, तेन तत्र कर्तुः अभिधानमस्ति। तर्हि कर्तृभिधानात् प्रथमः स्यात् इत्येवम्। तत्तु न दृश्यते। पाचकः गम्यते इति चेत् अयम् अपप्रयोगः अस्ति। साधुप्रयोगे तृतीया अस्ति। तर्हि तत्र भवदुक्तं प्रथमप्रयोजकमस्ति, परन्तु प्रथमा नास्ति इति कृत्वा कर्तृभिधानात् प्रथम इति भवता यदुक्तं तद् व्यभिचरितमस्ति। अनन्तरं चैत्रेण भुक्त्वा गम्यते, अत्रापि त्वाप्रत्ययः अस्ति। समानकर्तृकयोः पूर्वकाले इत्यनेन समानकर्तृत्वं, समानं कर्तृत्वम् अथवा समानकर्तृकत्वं वा तत्र त्वाप्रत्ययस्य अर्थः इति पूर्वं निरूपितं। तथा सति चैत्रेण भुक्त्वा इत्यस्मिन् स्थले त्वाप्रत्ययेन कर्तुरभिधानात् तत्र प्रथमा स्यात्, चैत्रः भुक्त्वा गम्यते इति स्यात्। परन्तु अयमपप्रयोगः, साधुप्रयोगो नास्ति। साधुप्रयोगः कः? चैत्रेण भुक्त्वा गम्यते इत्येव साधुप्रयोगः। तथा सति तत्र कर्तृत्वम् अभिहितं, परन्तु प्रथमा नास्ति, तृतीया अस्ति इति कृत्वा पुनः व्यभिचारः। प्रयोजकम् अस्ति, परन्तु प्रयोज्या प्रथमा नास्ति इत्येवम् अन्वय व्यभिचारो भवति। तृतीयाद्यनापत्तेः अकेन कृत्प्रत्ययेन कर्तुः त्वाप्रत्ययेन समानकर्तृत्वस्य उक्त्वा इत्यत्र च उपादानात् प्रथमायाः एव आपत्तेः, अतः प्रथमा एव स्यात्, तृतीया न स्यात् इति स्वाशयं विवृणोति इत्येवं दोषः अस्ति इति कृत्वा कर्तृभिधानं नाम कीदृशम् इत्येवं तत्र उच्यते। अत एव इति। अत एव नाम कृदादिभिरभिहितत्वे प्रथमा इति सामान्यरूपेण स्वीकारे दोषसत्त्वादेव। सामान्यरूपेण कृदाद्यभिहितत्वं कृत्तिङादिभिः अभिहितत्वम् इत्यदि उच्यते, सामान्यतः उच्यते, तर्हि दोषः अस्ति इति कृत्वा अस्माभिः अत एव परिष्कारः क्रियते। स्वान्वयीति कारकत्वान्वयिनी या क्रिया तत् प्रतिपादकेन इत्यर्थः। स्वं यद्वृत्तिकारकत्वम् इति पूर्वं निरूपितं तदेव स्वपदेन अत्र ग्राह्यते। एवम् पदेन वृत्त्या प्रतिपाद्यते। पदं किं किं भवितुमर्हति? तिङ् भवितुमर्हति, कृत् भवितुमर्हति, तद्धितः भवितुमर्हति, निपातः भवितुमर्हति इत्येवं। तिङ्कृत् तद्धितनिपातैः अन्यतमेन, तिङ्कृत् तद्धितनिपात अन्यतमेन पदेन वृत्त्या प्रतिपाद्यते इत्येवम्। तिङ्स्थले तु चैत्रः गच्छति, कृत्स्थले चैत्रः पाचकः इत्येवं। तद्धितस्थले तद्धितकृतपूर्वी इत्यादिषु स्थलेषु तत्र अभिधानमस्ति। तद्धितेनापि कर्तृत्वाद्यभिधानं भवति। निपातेन इव इत्यादि
शब्दस्थले यथा पूर्वं तत्र निरूपितं साम्प्रतमिति निपातेन इत्येवम्। वृत्त्या शक्तिलक्षण अन्यतररूपया वृत्त्या प्रतिपाद्यते तत्त्वं तादृशकारकत्वमेव अभेदत्वं। भाट्टदीपिकायां कस्मिन् स्थले तृतीये चतुर्थपादे सप्तमे कर्त्रधिकरणे तृतीयाध्याये चतुर्थे पादे सप्तमे कर्त्रधिकरणे 18 ऊनविंशतिसूत्रयोः अत्र निरूपणम् अस्ति इत्येवम्। लक्ष्य योजयति अस्ति च इति परिष्कारः कृतः तस्य समन्वयः प्रदर्श्यते अस्ति च इति अस्ति च इत्यादि ग्रन्थेन समन्वयः प्रदर्श्यते। अभीतकर्तृत्वे उदाहरति चैत्रः पचति तत्र कर्तारमादाय कर्म आदाय च निरूपणं क्रियते उदाहरणद्वयमस्ति। प्रथमतः अभीतकर्तृत्वमादाय उदाहरणं चैत्रः पचति इत्येवम्। अभीतकर्मत्वे उदाहरति ओदनः पच्यते यत्र कर्मणः अभिधानं तदादाय ओदनः पच्यते इत्येवं। तत्र सर्वत्र स्वान्वयीक्रिया इत्यादि यद्वृत्तिकारकत्वम् इत्यादि द्रष्टव्यं तदस्माभिः विशेषतः प्राक्कक्षायां दृष्टमस्ति इति। इत्येवं रीत्या अत्र लक्षणसमन्वयः भवति। कर्तृस्थले कर्मस्थले च पृथक् पृथक् लक्षणसमन्वयः प्रदर्शनीयः इत्येतदर्थम् उदाहरणद्वयमुक्तम्। निरुक्तक्रियापदेन अभिधानादित्यस्ति तत्र क्रियापदेन क्रियाबोधकतिङ्पदेन इत्येवं। क्रिया नाम कृतिः इति स्वीक्रियते अतः कृतिबोधकतिङ्पदेन अभिधानमस्ति। स्वान्वयीक्रियाप्रतिपादक इति विशेषविवक्षायाः प्रयोजनमाह पाचकेन गम्यते। इदम् अत्र विशेषतः लक्षणे प्रविष्टं तत्र स्वान्वयीक्रियाप्रतिपादकमिति स्वान्वयीक्रिया इत्यादि निवेशितं तद्वशादेव पाचकेन गम्यते इत्यत्र निर्णयः कर्तुं शक्यते। अतः विशेषविवक्षायाः किं प्रयोजनं पाचकेन गम्यते इत्यत्र निर्णयः एव प्रयोजनम्। अन्यथा तत्र कृता कर्तृत्वाभिधानमस्ति तिङा तु नास्ति अतः तृतीया वा प्रथमा वा अनुपवेति संशयः एव स्यात्। इदानीं स्वान्वयीक्रिया इत्यादिना वार्यते। चकारः तुशब्दार्थे पाचकेन गम्यते इत्यादौ च इति न पाचकेन गम्यते इत्यादौ तु इत्येवं वक्तव्यम् इत्येवम्। चकारः तु इत्यस्मिन् शब्दे तु इति शब्दस्य अर्थः तादृश अर्थे द्योतनीये चकारः प्रयुक्तः इत्येवम्। पुरुषस्य आश्रयस्य कृतुपात्तस्य पुरुषस्य नाम आश्रयस्य इत्येवम्। कृत्याश्रयः कर्ता अभिधीयते अतः तदभिप्रायेण पुरुषस्य नाम आश्रयस्य कृत्याश्रयस्य एव शब्दव्यावर्तिमाः न तु पाकक्रियया इत्येवं। गमनक्रियया एव अन्वयः तर्हि अन्यत्र क्व नास्ति पाकक्रियया अन्वयो नास्ति इत्येवम्। एवकारस्य व्यावर्त्यः अर्थः कः इति निरूपितं। विनिगमकमाह प्रथममिति। तत्र किमर्थं तथा गमनक्रियायामेव अन्वयः पाकक्रियायाम् अन्वयः किमर्थं नास्ति इत्यत्र विनिगमकमुच्यते। प्रथमं तस्याः एव तस्मिन् अन्वयात् तस्याः पाकक्रियायाः एव पुरुषे अन्वयः अस्ति प्रथमतः इति कृत्वा पुनः पुरुषः तत्र अन्वयितुं न प्रभवति इत्येवं तत्र विनिगमकमुच्यते प्रथममिति। तस्याः एव गमनक्रियायाः एव तस्याः एव तस्मिन् अन्वयात् गमनक्रियायाः इति न पाकक्रियायाः इत्यपेक्षते अत्र प्रायः मुद्रणदोषः अस्ति इति चिन्तयामि। पाकक्रियायाः एव अन्वयात् पाकक्रियायाः एव प्रथमतः तत्र चैत्रे पुरुषे अन्वयः अस्ति। चैत्रः इति न पुरुषे अन्वयः अस्ति एवमेव वक्तव्यम्। अन्वयादिति तथा च पाचकनिष्ठ कर्तृत्वान्वयिनी गमनक्रिया पाचक इत्यनेन पाकानुकूलकृत्याश्रयः। तर्हि प्रथमतः पाकानुकूलकृतिः आश्रये अन्वेति। अयं पुरुषः कृतौ नान्वेति कृतिरेव आश्रये अन्वेति। का कृतिः पाकानुकूलकृतिरेव आश्रये अन्वेति। अतः तस्याः एव तस्मिन् नाम पाकक्रियायाः एव तस्मिन् पाचके कृत्याश्रये पुरुषे अन्वयः अस्ति एवम् एव वक्तव्यं भवति। अस्तु तथा च पाचकनिष्ठकर्तृत्व अन्वयिनी गमनक्रिया तद्बोधकेन गम्यते इत्यत्र तिङ्पदेन कर्तृत्वस्य अभिधानाभावात् यतोहि कर्मणि प्रयोगः अस्ति अतः अभिहितत्वनिबन्धना प्रथमा न प्रवर्तते। पाचकेन इत्यत्र तृतीय प्रथमा न प्रवर्तते। स्वान्वयीक्रिया इत्यादि विशेषरूपेण अविवक्षायां तु
कृता-कर्तृ-उपात्तत्वात् प्रथमा दुर्वारा एव इति भावः। यदि एतादृशपरिष्कारः न क्रियते स्वान्वयिक्रिया इत्यादि विशेषतः तत्र विवक्षा न क्रियते, परिष्कारे तस्य घटकत्वं नास्ति, तथा सति कृता-कर्तृ-उपादानमस्ति पाचकेन इत्यत्र कर्तृ-उपादानमस्ति इति कृत्वा तत्र प्रथमा दुर्वारा एव स्यात् इत्येव। प्रथमा स्यादेव इति भावः। अत्र प्रथमा स्यादेव इत्यपेक्षया संशयः एव भवति। प्रथमा वा तृतीया वा आख्यातेन तु नाभीतम्, अनेन तु अभीतं, किं स्यादिदानीम् इत्येवम्। नन्वेवं कृदर्थस्य पुरुषस्य पश्चात् पाकक्रियायाः आश्रयाकाङ्क्षानिवृत्त्यर्थं तत्राप्यन्वयस्य वक्तव्यतया तादृशपदेन कर्तृत्वस्य उक्तत्वात् प्रथमा दुर्वारा। इदानीम् अस्य अवतरणिका दीयते। अन्वयश्च प्राथमिकशाब्दबोधे इत्येतदस्य अवतरणिका। नन्वेवम् अस्तु एवं भवता स्वीकृतं। कृदर्थस्य पुरुषस्य नाम पाकानुकूलकृतिमान् यः पुरुषः तस्य पश्चात् पाकक्रियायाः आश्रयाकाङ्क्षानिवृत्त्यर्थं तत्राप्यन्वयः वक्तव्यः। इदानीं पाकक्रियाया अस्ति, पाकक्रियायाः अपि आश्रयाकाङ्क्षा अस्ति। पाकक्रिया नाम पाकानुकूलकृतिः, तस्यापि आश्रयाकाङ्क्षा अस्ति। अतः आश्रयाकाङ्क्षायां सत्यां कृदुपात्तः कर्ता अपि उत्तरकाले तत्र अन्वयं प्राप्नोति। तादृश आकाङ्क्षानिवृत्त्यर्थं तत्राप्यन्वयस्य वक्तव्यतया। तत् शाब्दबोधे न भवति, मानसिकबोधे तथा भवति। अयमेव वस्तुतः तस्य आकाङ्क्षा एव न भवति। किमर्थं? पाकानुकूलकृत्याश्रयः पुरुषः प्रथमतः पदार्थोपस्थितिकाले एव पाचक इत्यनेन कथं पदार्थः उपस्थीयते? धात्वर्थः कृतो वन्वेति पाकानुकूलकृतिः, यत् मीमांसकानाम् एवं सिद्धान्तः अस्ति। कृत् स्थले यत्र कारक अभिधायिनी वृत्तिः अस्ति, तद्धितवृत्तिर्वा भवतु कृद्वृत्तिर्वा भवतु, कारक तत्र कृतिर्लक्ष्यते। अतः इदानीं भोज्यम् इत्यत्र भोजनं धात्वर्थः, कर्म प्रत्ययार्थः, हलो ण्यत् इत्यनेन ण्यत् प्रत्ययः अस्ति। ण्यत् प्रत्ययस्य कर्म अर्थः, भुज धातोः भोजनमित्यर्थः। अनयोः परस्परं सम्बन्धः न भवति। भोजनमपि कारकं, कर्म अपि कारकं, तस्मात् मध्ये कृतिः लक्ष्यते। अतः कारकसम्बन्धी वृत्तिसम्बन्धिनी यदि वृत्तिरस्ति, कारक अभिधायिनी यदि वृत्तिरस्ति, तत्र नियमेन अन्वय अनुपपत्तिः भवति। कारकाणां परस्परम् अन्वय इत्यादि न्यायेन अनुपपत्तिरस्ति इति मध्ये कृतिः विशेषणविधया लक्ष्यते, प्रकारविधया कृतिर्लक्ष्यते। कृतिसम्बन्धि कर्म इत्येवम्। अनन्तरं अत्रापि पाचकः इत्यत्र कृतिसम्बन्धि कर्तृत्वविशिष्टः कर्ता इत्येवम्। तस्यां कृतो धात्वर्थस्य अन्वयः पाककृतिः। तादृशकृतिः अत्र कृत्य आश्रय इत्येवं। तर्हि प्रथमतः एव पदार्थोपस्थितिकाले एव पाकानुकूलकृतिमान् इत्यर्थः लब्धः। तर्हि पुनः आश्रयाकाङ्क्षा नास्ति। पश्चात् पुनः पाकक्रियायाः आश्रयाकाङ्क्षा, तर्हि सा क्रिया एव तत्र अन्विता इति यद्यपि एवं नास्ति, तथापि अग्रे अवतरणिका देयेति कृत्वा एवम् उक्तम्। तत्राप्यन्वयस्य वक्तव्यतया। तत्राप्यन्वयो नाम पुनः पुरुषः स्वविशेषणीभूते कृतौ पुनः स्वयं विशेषणं भवति इत्येवं तत्र एवं न चिन्तनीयम्। अत्र एवं स्थितिर्नास्ति। आश्रयाकाङ्क्षा तु अस्ति, तत् प्रथमतः एव पदार्थोपस्थितिकाले एव वार्यते। अस्तु, तथापि तत्रापि सम्बन्धस्तु अस्ति। तादृशसम्बन्धमादाय अन्वयः इति नास्ति, सम्बन्धस्तु अस्ति। अस्तु, तत्र पुनः प्रथमा स्यात् इत्येवम्। अन्वयः नाम कीदृशः अन्वयः? मानसिकः अन्वयो वा इत्यादि तत्र वक्तव्यमस्ति। अतः एवं तत्र इदमपि स्थलं स्वीकृतं। वस्तुतः तत्र स्थलान्तरमेव अस्ति। किञ्च औदुम्बरो यूपो भवति। अत्र वस्तुतः दोषः नास्ति, अतः किञ्च इत्यारब्धम्। औदुम्बरो यूपो भवति स्वर्गकामो यजेत इत्यादौ प्रथमानापत्तिः। किमर्थं? तत्र लक्षणया प्रथमायाः कर्मत्वार्थकतया यूपं भावयेत्, स्वर्गं भावयेत् इत्यर्थात्
तत्कर्मत्वस्य स्वान्वयिक्रियाप्रतिपादक भवति यजते पदाभ्याम् अनभिधानात् अभिहितत्व अभावात् तत आह अन्वयश्चेति। औदुम्बरो यूपो भवति, यूपः भवति इत्यत्र औदुम्बरेण यूपं भावेदिति स्वीक्रियते। लक्षणया प्रथमायाः कर्तृत्वार्थकत्वं स्वीक्रियते। औदुम्बरेण यूपं भावयेत्। स्वर्गकामो यजेत, स्वर्गं यागेन भावयेत् इति स्वर्गं भावयेत् इत्यर्थः स्वीक्रियते। अतः उभयत्र यूपः इत्यत्र प्रथमायाः कर्मत्वे, स्वर्गकामः इत्यत्र प्रथमायाश्च कर्मत्वे लक्षणा स्वीक्रियते इति कृत्वा तत्र प्रथमा न स्यात्। यूपः इति वेदे या प्रथमा विभक्तिः श्रूयते, स्वर्गकामः इत्यत्र या प्रथमा विभक्तिः श्रूयते सा न स्यात्। किमर्थम्? लक्षणाया कर्मत्वरूपार्थः स्वीकृतः। तद्यत् कर्मत्वं तत् स्वान्वयिनी क्रिया भवति यजते इति पदेन प्रतिपाद्यमाना क्रियातः। भवति यजते पदाभ्यां तत् वृत्त्या नैव प्रतिपाद्यते कर्मत्वं, यतोहि कर्तरिप्रयोगः अस्ति भवति यजते यजेत इति। तत्र कर्मत्वाभिधानं नास्ति। अभिहितत्वम् इति न स्यात्। वृत्त्या प्रतिपाद्यते चेत् अभिहितत्वं न प्रतिपाद्यते इति कृत्वा तत्र अभिहितत्वं न स्यात्, अनभिहितत्वमेव स्यात्। अनभिहितत्वे सति तत्र प्रथमा न स्यात् इत्येवम् आपत्तिः। अतः अन्वयश्च प्राथमिकबोधविषयीभूतः एव ग्राह्य इत्येवं पङ्क्तिरारब्धा। स्वान्वयी क्रियेत्यत्र विवक्षितः अन्वयस्तु इत्यर्थः। स्वान्वयी क्रिया इत्यत्र स्व अन्वय अनियोगिनी क्रिया इत्यर्थः। तत्र अन्वय अनियोगिनी इत्यत्र प्रविष्टः यः अन्वयः सः प्राथमिकबोधविषयीभूत एव ग्राह्यः। प्राथमिकेति प्रथमतः जायमानबोधे इत्यर्थः। स च प्राथमिकबोधः शक्तिजन्यः लक्षणाजन्यो वा तत्र इदं नास्ति। यत्र अन्वयानुपपत्तिर्नास्ति तत्र शक्तिजन्यः प्राथमिकबोधो भवति। यत्र अन्वयानुपपत्तिरस्ति तत्र लक्षणाजन्यः प्राथमिकः शाब्दबोधो भवति इत्येवम्। शक्तिजन्यप्राथमिकबोधविषयस्य अन्वयस्य उदाहरणम् औदुम्बरो यूपो भवति, स्वर्गकामो यजेते इत्यादि। तत्र तात्पर्यानुपपत्त्या एव लक्षण, अन्वयानुपपत्त्या लक्षणा नास्ति। यत्र तात्पर्यानुपपत्त्या लक्षणां स्वीकृत्य एवं बोधान्तरमुच्यते तत्र शक्तिजन्यप्राथमिकबोधः एव भवति, तादृश अन्वयः एव भवति। तत्र औदुम्बरयूपो भवति, स्वर्गकामो यजेते इत्युदाहरणं। प्राथमिकबोधः द्विविधः, शक्तिजन्यः लक्षणाजन्यः। शक्तिजन्यः क्व भवति? यत्र अन्वयानुपपत्तिर्नास्ति तत्र शक्तिजन्यः प्राथमिकबोधो भवति। अनन्तरं वैयर्थ्यप्रतिसन्धानेन लक्षणा स्वीक्रियते इत्येवमस्ति स्थितिः। अतः अत्र अन्वयानुपपत्तिर्नास्ति, अतः शक्तिजन्यः एव प्राथमिकबोधः। तद्विषयीभूतः अन्वयः अत्र द्रष्टुं शक्यते इत्येव। तेन प्राथमिकबोधविषय अन्वयस्वीकारेण अन्वयः प्राथमिकबोधविषयीभूत एव ग्राह्यः इति स्वीकारेण अत्र प्रथमायाः उपपादनं कर्तुं शक्यते इत्यभिप्रायः। कर्मत्वादिलक्षणायामपि इति अयमर्थः। यजेत स्वर्गकामः इत्यत्र स्वर्गकामनिष्ठा यागभावना इत्येकः प्राथमिको बोधः। स्वर्गकामनिष्ठा नाम स्वर्गकामकर्त्रिका यागकर्णिका भावना इत्येवं प्राथमिकः बोधो भवति। ततः लक्षणया स्वर्गकामशब्दः विशेषणभूतं स्वर्गं प्रथमा च कर्मत्वं बोधयति। ततः नाम प्राथमिकबोधादनन्तरं स्वर्गकामशब्दः लक्षणया विशेषणभूतं स्वर्गं बोधयति। विशेषणभूतं नाम स्वर्गकामः इत्यत्र स्वर्गविषयककामनावान् अर्थः। तत्र विशेषणीभूतः यः स्वर्गः सः स्वर्गकामशब्देन लक्ष्यते। प्रथम स्वर्गकामः इति या प्रथमा, तया च प्रथमा सा च प्रथमा कर्मत्वं बोधयति लक्षणया। तथा च यागेन स्वर्गं भावयेदिति द्वितीयः बोधः। स्वर्गकामनिष्ठा यागभावना इति प्राथमिकः बोधः, यागेन स्वर्गं भावयेदिति द्वितीयः बोधः इत्येवं। तत्र प्राथमिकबोधे स्वर्गकामवृत्ति कर्तृत्वस्य स्वान्वयी यागक्रियाबोधकपदेन प्रतिपादितत्वात् अभिहितत्वनिबन्धना प्रथमा सिद्ध्यति। प्राथमिकबोधमादायैव विचारः कर्तव्यः इत्युक्तं। प्राथमिकबोधे स्वर्गकामवृत्तिकर्तृत्वस्य यद्वृत्ति स्वर्गकामवृत्तिकर्तृत्वं स्वान्वयिनी क्रिया, तत्र अन्वयः प्राथमिकबोधीयः स्वीकृतः। तर्हि स्वर्गकामकर्तृत्वं यजेत इत्यत्र भावनायाम् अन्वयः। अतः स्वान्वयी क्रिया
यागानुकूला कृतिः तादृशक्रियाबोधकं पदम् आख्यातं तेन वृत्त्या प्रतिपादितमस्ति इति कृत्वा अभेतत्वम् अतः अभेतत्वमस्ति इति कृत्वा स्वर्गकामपदादनन्तरं प्रथम उपपादयितुं शक्यते एवम् अतः अभिहितत्वनिबन्धना प्रथम अत्र सिद्ध्यति एतदर्थमेव प्राथमिकशाब्दबोधविषयीभूतः एव अन्वयः विवक्षितः इति तदाह प्राथमिके तदर्थमेव अन्वये प्राथमिकशाब्दबोधविषयत्वमिति विशेषणं दत्तम् तत्र यूपो भवति औदुम्बरयूपो भवति इत्यत्र उच्यते भूधात्वर्थः भवनम् आख्यातार्थः आश्रयत्वं यूपवृत्ति भवनाश्रयत्वमिति प्राथमिकः बोधः अत्र अस्मिन् स्तरे उक्तत्वात् भवति यजते इत्येताभ्यां यजेत भवति यजेत इत्येताभ्यां पदाभ्याम् उक्तत्वात् कर्तृत्वस्य तत्र प्राथमिकबोधे न च तत्र प्रमाणाभावः इत्यत्र तत्र इत्यस्ति तत्र नाम प्राथमिकबोधे प्रमाणाभावः इति तथा च स्वर्गं भावयेदित्येव तत्र बोधात् तत्र स्वर्गवृत्तिकर्मत्वस्य प्रतिपादनात् प्रथम अनुपपत्तिरेव इति शङ्कितुराशय प्राथमिकबोध इति पदार्थ एव नास्ति तथा सति किं स्यात् स्वर्गं भावयेत् इत्यत्र कर्मत्वम् एव बुध्यते कर्मत्वं तादृश यजेत इत्यनेन वृत्त्या न प्रतिपाद्यते इति कृत्वा तत्र प्रथमा न स्यादित्येवं शङ्कितुः तावत्पर्यन्तम् आशङ्का अस्ति इत्येवम् अतः प्राथमिकबोधः वार्यते तेन समाधत्ते तथात्वेति तथात्वे नाम प्राथमिकबोधाभावे इत्यर्थः प्राथमिकबोधः यदि न स्वीक्रियते चेत् इत्यर्थः धर्मिज्ञानाभावेन इत्येवम् अयमर्थः स्वर्गकामशब्दः अधिकारिसमर्पकः स्वर्गकामशब्दः अधिकारिसमर्पकः स्वर्गकामः यागं कुर्यादिति तद्वाक्यार्थः स्वर्गकामः यागं कुर्यात् सामान्यतः उच्यते अधिकारिसमर्पकः स्वर्गकामशब्दः तत्र च फलेच्छावतः पुरुषस्य कर्तृत्वेन अर्थात् प्राप्तिसम्भवात् फलेच्छावान् यः पुरुषः यस्य फले इच्छा अस्ति सः तादृशफलसाधनीभूते यागे प्रवर्तते तस्य कर्तृत्वम् अर्थादेव लभ्यते इति कृत्वा तद्बोधने स्वर्गकामशब्दः व्यर्थः अतः अर्थादेव प्राप्तिसम्भवात् कर्तृत्वस्य फलेच्छावतः पुरुषस्य यत् कर्तृत्वं तद् अर्थतः एव लब्धुं शक्यते इति कृत्वा स्वर्गकामशब्दः व्यर्थः आपद्येत अतस्तत् सार्थक्याय सः शब्दः लक्षणया विशेषणीभूतं स्वर्गं बोधयति इति स्वीकृतम् अतः प्रथमतः धर्मिज्ञानं भवति नाम अधिकारी स्वर्गकामः अधिकारी इति ज्ञानं भवति तदुत्तरकाले एव यस्य अपेक्षा नास्ति इत्येवं वैयर्थ्यं प्रतिसन्धीयते तदुत्तरकाले लक्षणया तात्पर्यानुपपत्तिम् अनुसन्धाय नाम तात्पर्यादिकं ज्ञात्वा लक्षणया स्वर्गः तत्र बुध्यते इत्येवमस्ति स्थितिः परिशेषात् धात्वर्थस्य करणत्वं भावनायां पूर्वं कर्मत्वमुक्तं यागं कुर्यादिति तत्र कर्मत्वेन स्वर्गः अन्वितश्चेत् परिशेषादेव धात्वर्थस्य करणत्वं स्वीक्रियते प्रथमा च कर्मत्वार्थिक इति स्वर्गं यागेन भावेदिति वाक्यार्थः सिद्ध्यति स्वर्गकामः इत्यत्र प्रथम कर्मत्वार्थिक इत्येवं स्वीक्रियते इति एवं स्थितिः अस्ति तत्र प्राथमिकबोधाभावे प्राथमिकबोधः एव यदि न स्वीक्रियते अधिकारिरूपधर्मिज्ञानं नास्ति स्वर्गकामः यागं कुर्यादिति अधिकारी स्वर्गकामः इत्येवं धर्मिज्ञानमेव नास्ति मास्तु इति उच्यते तदभावे यदि धर्मिज्ञानं नास्ति स्वर्गकामशब्दस्य वैयर्थ्यं न प्रतिसन्धीयते अधिकारिज्ञानमस्ति चेदेव अस्य अपेक्षा नास्ति अयमर्थः प्रमाणान्तरेणापि ज्ञातुं शक्यते इति वैयर्थ्यं प्रतिसन्धातुं शक्यते इदानीं तदेव नास्ति अधिकारिज्ञानमेव नास्ति इति कृत्वा अस्तु वैयर्थ्यज्ञानाभावे तदभावे वैयर्थ्यप्रतिसन्धानं नास्ति चेत् तात्पर्यज्ञानमपि न भवति वैयर्थ्यं प्रतिसन्धीयते चेत् तात्पर्यान्तरमस्ति तुन्नीयते अत्र वैयर्थ्यप्रतिसन्धानमेव नास्ति चेत् तात्पर्यज्ञानमपि न भवति इति कृत्वा लक्षणैव न प्रसरेत् तात्पर्यज्ञानाभावात् अन्वयानुपपत्तिर्नास्ति तात्पर्यानुपपत्त्यर्थं वैयर्थ्यप्रतिसन्धानं पूर्वमपेक्षते तदपि नास्ति इति कृत्वा तत्र लक्षणं न स्यात् तथा च लक्षणया स्वर्गकामशब्दः स्वर्गरूपभाव्यसमर्पकः इति यः सिद्धान्तः सः व्याकुप्येत अतः तत्र प्राथमिकबोधः अङ्गीकार्यः तदाह वैयर्थ्यप्रतिसन्धानाभावादिति
स्वर्गकामशब्दस्य तदभावादित्यर्थः। वैयर्त्यप्रतिसन्धानं न स्यात् प्राथमिकबोधाभावे। यदपि तत्र आख्यातपदसमानाधिकरणं स्वर्गकामपदं तदपि न कर्तृपरम् इत्यादि ग्रन्थव्याख्यावसरे स्पष्टं प्रतिपादयिष्यामः। एषः अंशः तत्र विशेषतः उच्यते। समानाधिकरणं स्वर्गकामपदं यद्यपि आख्यातपदसामानाधिकरण्यमस्ति स्वर्गकामः यजेते, तथापि तत् कर्तृपरं न भवति इत्यग्रे व्यवस्थाप्यते। तत्काले अयमंशः पुनः विशेषतः निरूप्यते इत्येवम्। लक्षणाजन्यशाब्दबोधस्य प्राथमिकत्वे विचारः। एतावता किं निरूपितमिति चेत् शक्तिजन्यः यः बोधः, पूर्वं तत्र अंशद्वयम् उक्तमासीत्। प्राथमिकबोधः द्विविधो भवति, शक्तिजन्यः लक्षणाजन्यः इत्येवम्। शक्तिजन्यप्राथमिकबोधस्य तत्र उदाहरणं दत्तम्, औदुम्बरो यूपो भवति स्वर्गकाम यजेत इत्येवम्। इदानीं लक्षणाजन्यः यः शाब्दबोधः, लक्षणाजन्यः यः प्राथमिकः शाब्दबोधः, तस्य विचारः क्रियते। लक्षणाजन्यशाब्दबोधस्य प्राथमिकत्वे विचारः, प्राथमिकत्वस्य विचारः। अत एव यत्र अन्वयानुपपत्त्यैव लक्षणा, तत्र लक्षणाजन्यशाब्दबोधस्यैव प्राथमिकत्वात् तत्र च कर्तृत्व अनुक्तौ प्रथमान्तस्य अयोग्यत्वमेव इत्येवम्। तत्र अत एव इत्यत्र एवं व्याख्यातं, प्राथमिकशाब्दबोधे इति उक्तत्वादेव तत्र लक्षणाजन्य तत्र अन्वयः कीदृशः, प्राथमिकशाब्दबोधविषयीभूतः एव इत्येवम् उक्तं। न तु शक्तिजन्यशाब्दबोधविषयीभू इति न। शक्तिजन्यशाब्दबोधविषयीभू इति किमपि नोक्तं, प्राथमिकः इति। प्राथमिकशाब्दबोधः लक्षणाजन्योऽपि भवितुमर्हति। अत एव प्राथमिकशाब्दबोध इत्युक्तत्वादेव यत्र अन्वयानुपपत्त्यैव लक्षणा स्वीक्रियते। पूर्वं तावत् किम् आसीत्, अन्वयानुपपत्तिर्नासीत्, अन्वयः उपपन्नः एव आसीत्, परन्तु वैयर्थ्यम् अस्ति, व्यर्थता अस्ति इति कृत्वा तात्पर्यानुपपत्त्या लक्षणा स्वीकृता। यत्र तथा नास्ति, अन्वयानुपपत्त्या लक्षणा वर्तते, तत्र लक्षणाजन्यशाब्दबोधः एव प्राथमिकः इति वक्तव्यम्। यतोहि अन्यथा प्राथमिकशाब्दबोधः वक्तुमेव न शक्यते, सः बाधितः भवति किल। अन्वयः एव अनुपपन्नश्चेत् बाधितार्थबोधकत्वात् शक्तिजन्यप्राथमिकशाब्दबोध इति वक्तुमेव न शक्यते। शक्तिजन्यबोध उच्यते, अन्वयानुपपन्नः अस्ति इति कृत्वा बाधितार्थबोधकत्वं स्यात् वाक्यस्य। अतः तत्र लक्षणाजन्यशाब्दबोधः एव प्राथमिकः इति स्वीक्रियते। तत्र च कर्तृत्व अनुक्तौ, तत्र लक्षणाजन्यशाब्दबोधस्थले शाब्दबोधस्य प्राथमिकत्वम् इति, तत्र च कर्तृत्व अनुक्तौ नाम एवमस्ति, तत्र प्रथमा प्रयुज्यते, परन्तु तद् यद्वृत्ति नाम यादृशपदादनन्तरं प्रथमा अस्ति, तादृशपदार्थस्य यत् कर्तृत्वं तत् नैव उच्यते केनापि पदेन, तत्र नैव प्रतिपाद्यते, अभिधीयते। तथा सति प्रथमान्तस्य तत्र अयोग्यत्वमेव इत्येवं। तत्र पाठभेदोऽप्यस्ति, करणत्वस्य अनुक्तौ इत्यस्ति, उभयथापि वक्तुं शक्यते। अग्रे उदाहरणं दृष्ट्वा अयमंशः स्पष्टे भविष्यति। अतः तत्र प्रथमान्तस्य अयोग्यत्वमेव। यथा अग्निना चैत्रः पाके यतते इत्यर्थे अग्निश्चैत्रः पाके यतते इति वाक्यप्रयोगः। किं वक्तव्यमासीत्, चैत्रः अग्निना पाके यतते, अग्निं करणत्वेन स्वीकृत्य चैत्रः पाके यतते, पाकानुकूलकृतिमान् अस्ति। अग्निना पाकः हस्तेन क्रियते, चैत्रेण अग्निना पाकः क्रियते इत्यर्थः। अतः अग्निना चैत्रः पाकं करोति इति वक्तव्ये, पाके यतते इति एवम् इति वक्तव्यमासीत्। परन्तु पुरुषः किं वदति, अग्निः चैत्रः पाके यतते इति वदति। अग्निना इति वक्तव्ये, अग्निः इति वदति। तत्र अयं वस्तुतः असाधुः एव, परन्तु वक्तुः विवक्षा ज्ञायते चेत् लक्षणां स्वीकृत्य अस्माभिः शाब्दबोधः वर्णयितुं शक्यते। अग्निना चैत्रः पाके यतते इत्यस्मिन् अर्थे अग्निश्चैत्रः पाके यतते इति यदा प्रयोगः क्रियते, तत्काले अन्वयानुपपत्तिरस्ति। अग्निश्चैत्रः पाके यतते इति अन्वयः अनुपपन्नः अस्ति। अत्र हि प्रथमायाः करणत्वलक्षणया शाब्दबोधः अग्निः इति या प्रथमा अस्ति, अग्निः इत्यत्र प्रथमा, सा प्रथमा करणत्वे करणत्वे लाक्षणिकी अस्ति, सा प्रथमा।
अतः प्रथमायाः करणत्वलक्षणा अस्ति। अत्र हि अन्वयानुपपत्ति एव करणत्वलक्षणा। लक्षणा कीदृशी लक्षणा? कीदृशी लक्षणा नाम किं प्रयुक्ता लक्षणा इति चेत् अन्वयानुपपत्तिप्रयुक्ता एव इयं लक्षणा अस्ति, तात्पर्यानुपपत्तिर्नास्ति इत्येवम्। अतः अन्वयानुपपत्तिः अत्र करणत्वे लक्षणा स्वीक्रियते। तात्पर्यानुपपत्तिरिति अन्वयः उपपन्नः तात्पर्यं नोपपन्नम् इत्येतदर्थं लक्षण इति न, अन्वयः नोपपन्नः अस्ति इत्येवम्। अतः अत्र लक्षणा स्वीक्रियते। अतस्तत्र लक्षणातः पूर्वं शाब्दबोधाभावात् अयमेव बोधः प्राथमिको वाच्यः। लक्षणातः पूर्वं तत्र यदि भवता लक्षणा न स्वीक्रियते, लक्षणाम् अस्वीकृत्य कश्चित् बोधः इति वक्तुमेव न शक्यते, सः बाधितार्थकः स्यात्। अतः बोधात् पूर्वमेव तत्र लक्षणा स्वीक्रियते, प्राथमिकबोधात् पूर्वमेव लक्षणा स्वीक्रियते इति स्थितिः सम्यगस्ति। अतः लक्षणातः पूर्वं शाब्दबोधः एव न भवति। किमर्थं? बाधज्ञानमस्ति। बाधज्ञानमस्ति चेत् तत्र किं भवति? अन्वयानुपपत्तिज्ञानमस्ति, नाम बाधज्ञानमस्ति चेत् शाब्दबोधो न भवति। बाधज्ञानस्य शाब्दबोधप्रतिबन्धकत्वात् शाब्दबोधो न भवति इति कृत्वा लक्षणां स्वीकृत्य एव शाब्दबोधः वक्तव्यः। तर्हि प्राथमिकबोधः कः? लक्षणाजन्यः बोधः एव प्राथमिकः इति वक्तव्यम्, अन्यगतिर्नास्ति अत्र। न च तदानीं भासमानं करणत्वं स्वान्वयिक्रियाप्रतिपादकेन यतते इति पदेनोक्तम्। न च तदानीं नाम लक्षणाजन्य बोधः, शाब्दबोधः प्राथमिकः इति या स्थितिरस्ति, तादृशलक्षणाजन्यप्राथमिके शाब्दबोधे भासमानं यत् करणत्वं लक्षणया अग्निः इत्यत्र प्रथमया करणत्वं लक्षितम्, इदं यद् भासमानं करणत्वं स्वान्वयिक्रियाप्रतिपादकेन स्वं करणत्वम्, अग्निनिष्ठं करणत्वं, तदन्वयिनी क्रिया यतते इत्यत्र आख्यातोपात्त आश्रयत्वरूपिणी क्रिया, तादृशक्रिया प्रतिपादकं पदं यतते इति आख्यातं। तेन पदेन इदं करणत्वं न अभिहितं वृत्त्या नोक्तमस्ति। यतते इत्यनेन कर्तृत्वम् अभिधीयते, कर्तरिप्रयोगः अस्ति, करणत्वं नाभिधीयते इति कृत्वा तत्र प्रथमा नैव युज्यते इत्यभिप्रायः। प्रथमान्तस्य अयोग्यत्वमेव। किमर्थं? तत्र करणत्वम् अनुक्तं, मया पूर्वमुक्तं तत्र पाठभेदः अस्ति, तत्र च करणत्वस्य अनुक्तौ इत्येवं। करणत्वं नोक्तमस्ति प्राथमिकशाब्दबोधे, तत्र च नाम प्राथमिकलक्षणाजन्यप्राथमिके शाब्दबोधे करणत्व अनुक्तौ, करणत्वस्य अत्र उपादानं नास्ति इति कृत्वा यत् प्रथमान्तम् अग्निः इति या प्रथमा सा अनुपपन्ना एव, अयोग्य एव इत्येवम् पदेन नोक्तं। तस्मात् प्रथमान्तस्य अयोग्यत्वमेव, प्रथमान्तस्य अयोग्यत्वमेव इत्यत्र हेतुः। भासमानं करणत्वं स्वान्वयिक्रियाप्रतिपादकेन यतते इति पदेन नोक्तं, यस्मात् न च उक्तं, तस्मात् प्रथमान्तस्य अयोग्यत्वमेव। अस्तु, इदानीं कर्तृत्व अनुक्तौ इत्यपि स्वीकर्तुं शक्यते। यत्तु यतते इत्यनेन उक्तं कर्तृत्वम्, एतद् व्याख्यानानुरोधेन कर्तृत्वम् इत्यपि स्वीकर्तुं शक्यते। कर्तृत्व अनुक्तौ इति पाठः एतदभिप्रायेण अस्ति। अस्तु, इदानीम् एवं वदामः, यतते इत्यत्र कर्तृत्वम् अभिहितम्, अतः तत्र अग्निः इत्यत्र प्रथमा भवतु, कर्तुः अभिधानमस्ति इति कृत्वा अग्निपदादनन्तरं प्रथमा भवतु इति प्रश्नः भवितुमर्हति। तत्र उच्यते यत्तु यतते इत्यनेन उक्तं कर्तृत्वं, यतते इत्यनेन कर्तृत्वमुक्तं, न तदग्निवृत्ति इति प्रथमाप्रयोजकरूपाभावात् तद्वाक्यं तस्मिन्नर्थे असाधु इत्यनेन कर्तृत्वं यद्यप्युक्तमस्ति, परन्तु तद्यत् कर्तृत्वं तद् अग्निवृत्ति नास्ति। यतते इत्यनेन बुध्यमानं कर्तृत्वं चैत्रवृत्ति, अग्निवृत्ति नास्ति। नाम अग्निनिष्ठं कर्तृत्वं तत् यतते इत्यनेन अन्वेति इति इत्येवं वक्तुं न शक्यते। यतोहि यतते इत्यनेन अग्निनिष्ठकर्तृत्व स्य बोधो नास्ति। स्वान्वयिक्रिया प्रतिपादकेन पदेन वृत्त्या प्रतिपाद्यते। यतते इत्यनेन प्रतिपाद्यमानं कर्तृत्वम् अग्निनिष्ठं नास्ति, चैत्रनिष्ठमस्ति। यद्वृत्तिकारकत्वं क्रियाप्रतिपादकेन पदेन वृत्त्या प्रतिपाद्यते, तत्त्वमभितत्वम् अग्निनिष्ठं कर्तृत्वं नैव प्रतिपाद्यते, अपि तु चैत्रनिष्ठं कर्तृत्वमेव यतते इति प्रतिपाद्यते इति कृत्वा
कर्तृत्व अनुक्तौ यतते इत्यनेन अग्निनिष्ठं कर्तृत्वं नोक्तमस्ति इति कृत्वा प्रथमा अनुपपन्ना एव अस्ति एवम् न च तदानीमिति पङ्क्तिमाश्रित्य यदि निरूपणं क्रियते करणत्वस्य अनुक्तमिति युज्यते यतते इत्यनेन उक्तं कर्तृत्वम् इत्यादि इमां पङ्क्तिमादाय विचारः क्रियते कर्तृत्वानुक्तम् इत्यपि युज्यते पाठभेदः अस्ति उभयमपि युज्यते इत्येवम् अतः अत्रापि पुनः प्रथमा अनुपपन्ना एव अत्र प्रथमया करणत्वं लक्ष्यते तच्च करणत्वं यतते इत्यनेन नैव अभिधीयते अतः प्रथमा असाधु यत् प्रथमया बुध्यते कर्तृत्वम् तत् यतते इत्यनेन नाभिहितं यतते इत्यनेन बुध्यमानं कर्तृत्वं चैत्रनिष्ठम् अग्निनिष्ठं नास्ति उभयथापि अग्निः इति प्रथमा नैव युज्यते इत्येवम् अतः तद्वाक्यं तस्मिन् अर्थे असाधु अग्निश्चैत्रः पाके यतते इति वाक्यम् अग्निना चैत्रः पाके यतते इत्यस्मिन् अर्थे असाधुरेव लक्षणां स्वीकृत्य कथञ्चित् समर्थ्येत तदन्यत् स्वरसतः असाधुरेव इत्येवम् असाधु एव वाक्यम् इत्येवम् इति सामान्यतः लक्षणाजन्यशाब्दबोधस्थले कथम् इत्येवं तत्र प्रसङ्गान् निरूपणं कृतं वस्तुतः मुख्यविचारः को आरब्धः इति चेत् पाचकेन गम्यते इत्यत्र कथम् इत्येव तत्र उभयथापि कर्तुः अभिधानमप्यस्ति अनभिधानमप्यस्ति अतः प्रथमा स्याद्वा तृतीया स्याद्वा इत्यादि विचारः आसीत् तद् यद्वृत्तिकारकत्वमित्यनेन तत्र विचारः निरूपितः तत्र पुनः निगमनमुच्यते उक्तविधं तद्वृत्तिकर्तृत्वं न कर्माख्यातेन अभिहितमिति युक्तैव तत्र तृतीय इदानीं को गम्यते पाचकेन गम्यते को गम्यते इति नाम कः विचारः इदानीं क्रियते इति चेत् पाचकेन गम्यते इति वाक्यसम्बन्धिविचारः उक्तविधं तद्वृत्तिकर्तृत्वम् उक्तविधं यद्वृत्तिकारकत्वं स्वान्वयिक्रियापदेन पदेन वृत्त्या प्रतिपाद्यते इत्यादि यत् उक्तं तद्वृत्तिकर्तृत्वं वृत्तिकर्तृत्वं पाचकवृत्तिकर्तृत्वं पाचकेन गम्यते इत्यत्र तद्वृत्ति पाचकवृत्तिकर्तृत्वम् उक्तविधं कर्तृत्वं न कर्माख्यातेन अभिहितं गम्यते इति कर्माख्यातेन तद् पाचकवृत्तिकर्तृत्वं नाभिहितमस्ति इति कृत्वा युक्तैव तत्र तृतीय पाचकेन गम्यते इत्यत्र तृतीय युज्यते इत्येवम् इदानीं पाचकेन गम्यते इति इत्यस्मिन् स्थले उपपादनं कृतं चैत्रेण भुक्त्वा गम्यते इत्यत्र का स्थितिः तत्र यथा पाचकेन गम्यते इत्यत्र अनुपपत्तिरस्ति तद्वत् चैत्रेण भुक्त्वा गम्यते इत्यत्राप्यनुपपत्तिः अस्ति किमर्थं भुक्त्वा इत्यनेन समानकर्तृकत्वं बुध्यते इति कृत्वा चैत्रेण इति प्रथमा तृतीया न स्यात् यतोहि तत्र भुक्त्वा इति समानकर्तृकत्वस्य अभिधानमस्ति इति कृत्वा प्रथमा स्याद्वा गम्यते इत्यनेन कर्मत्वस्य अभिधानमस्ति कर्तृत्वस्य अभिधानं नास्ति इति कृत्वा तृतीया स्याद्वा इति अनुपपत्तिर्या अस्ति तादृश अनुपपत्तिवारणार्थं स्वान्वयिक्रिया इत्यादिकम् उक्तं तदुक्त्वापि पुनः अत्र विशेषतः विचारो भवति चैत्रवृत्ति चैत्रः भुक्त्वा इत्यत्र अन्वेति वा गम्यते इत्यत्र अन्वेति वा पाचकेन गम्यते इत्यत्र तत्र निरूपणं कृतं यतोहि तत्र पाकः एव कर्तर्यन्वेति अतः तत्र पाके कर्तुः अन्वयो न भवति गमने एव अन्वयः इति स्वरसतः सिद्धः अस्ति तद्वदत्र निर्णयः न भवति यतोहि चैत्रस्य भुक्त्वा इत्यत्राप्यन्वयः वक्तुं शक्यते गम्यते इत्यत्राप्यन्वयः वक्तुं शक्यते अनुपपत्तिर्नास्ति तत्र यथा पाकः कर्तरि अन्वेति तद्वद् अत्र तत्र तु कृदन्तत्वादेव धात्वर्थस्य कृत् स्थले नियमेन विशेषणत्वं भवति अतः तत्र निर्णयः स्वरसतः जायते अत्र तु तथा निर्णयः न भवति अतः चैत्रेण भुक्त्वा गम्यते इत्यत्र कथं भुक्त्वा इत्यत्र कर्तृत्वम् अभिहितं गम्यते इत्यत्र कर्तृत्वं नाभिहितम् अतः तत्र तृतीया वा प्रथमा वा निर्णयः न भवति स्वान्वयी इत्युच्यते चेदपि को अन्वयः न ज्ञायते भुक्त्वा इत्यत्र अन्वयश्चेत् प्रथमा स्यात् गम्यते इत्यत्र अन्वयः चेत् तृतीया स्यात् भुक्त्वा इत्यत्र अन्वयः स्वीकर्तुं शक्यते तथा सति तत्र तृतीया न स्यात् प्रथमा स्यात् इत्यादि आपत्तिः तत्र उच्यते इत्यत्र चैत्रस्य भुजिक्रियायाम् अनन्वयात् तत्र अन्वयः न स्वीक्रियते तत्र अन्वयः स्वीक्रियेत तर्हि चैत्रेण इति तृतीया न स्यात् यस्मात् तृतीया श्रूयते सा च उपपादनीया तृतीया तस्मात्
गमनक्रियायामेव अन्वयाङ्गीकारेण। तृतीयोपपत्तिः भुक्त्वा चैत्रेण गम्यते इत्यर्थः। चैत्रेण गम्यते, अतः चैत्रः गम्यते इत्यत्रैव सम्बन्धं प्राप्नोति। तस्मात् चैत्रवृत्तिकर्तृत्वं स्वान्वयी क्रिया नाम गम्यते इत्यत्र क्रिया, तत्प्रतिपादकं पदम् आख्यातं कर्माख्यातं, तेन पदेन वृत्त्या न प्रतिपाद्यते, कर्माख्यातेन कर्तृत्वं नैव प्रतिपाद्यते इति कृत्वा अभिहितत्वं नास्ति। अनभिहितत्वात् कर्तृकरणयोस्तृतीय इत्यनेन तृतीय उपपादयितुं शक्यते। अतः चैत्रस्य भुक्त्वा इत्यत्र अन्वयः नास्ति, गम्यते इत्यत्रैव अन्वयः। अतः तत्र तृतीयोपपादनं सुलभतया कर्तुं शक्यते इत्यंशः अत्र दृष्टः। तदुत्तरकाले व्याख्यानं तदग्रिमकक्षायां भवतु। नमस्कारः।